श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकोनषष्टितमः सर्गः। तस्मिन्हते राक्षससैन्यपाले प्लवङ्गमाना मृषमेभेन युद्धे भीमायुधं सागरवेगतुल्यं विदुद्रुवे राक्षसराजसैन्यं गत्वा तु रक्षोऽधिपते शशंसुः सेनापतिं पावकसूनुशस्तम्। तच्चापि तेषां वचनं निशम्य रक्षोऽधिपः क्रोधवशं जगाम सङ्ख्ये प्रहस्तं निहतं निशम्य क्रोधादितः शोकपरीतचेताः। उवाच तान् राक्षसयूतमुख्यान् इन्द्रो यथा निर्जरयूतमुख्यान् नावज्ञारिपवे कार्या चैरेन्द्रबलसाधनः सुदीत सैन्यपालो मे सानुयात्र सकुञ्जरः। सोऽहं रिपुविनाशाय विजयाया विचारयन् स्वयमेव गमिष्यामि रणशीर्षं तदद्भुतम् अद्य तद्वानरानीकं रामं च सह लक्ष्मणं निर्दहिष्यामि बाणौ गैर्वनं दीप्तरिवाग्निभिः अद्य संतर्पयिष्यामि पृथिवीं कपिशोणितैः। स एवमुक्त्वा ज्वलनप्रकाशं रथं तुरङ्गोत्तमराजियुक्तं प्रकाशमानं वपुषा ज्वलन्तं समारुरोहामरराजशत्रुः। सशङ्कभैरीपनवप्रणादैः आस्फोटितक्षवेटितसिंहनादैः पुण्यैस्तवैश्चापि सपूज्यमानस्तदाययौ राक्षसराजमुख्यः। स शैलजीमूतनिकाशरूपैर्मासाशनैः पावकदीप्तनेत्रैः बभौ वृतो राक्षसराजमुख्यो भूतैर्वृतो रुद्र इवामरेशः। ततो नगर्या सहसा महौजा निष्क्रम्य तद्वानरसैन्यमुग्रम् महार्णवाभ्यस्तनितं ददर्श समुद्यतं पादपशैलहस्तं। तद्राक्षसानीकमतिप्रचण्ड मालोक्य रामो भुजरेन्द्रबाहुः। विभीषणं शस्त्रभृतां वरिष्ठम् उवाच सेनानुगतः पृथुश्री नानापताकाध्वजच्छत्रजुष्टं प्रासासिशूलयुधशस्त्रजुष्टं कस्येदमक्षोभ्यमभीरुजुष्टं सैन्यं महेन्द्रोपमनागजुष्टम्। ततस्तु रामस्य निशम्य वाक्यं विभीषणशक्रसमानवीर्यः शशंस रामस्य बलप्रवेकं महात्मनां राक्षसपुङ्गवानां योऽसौ गजस्कन्धगतो महात्मा नवोदितार्कोपमताम्रवक्तः। सङ्कम्पयन्नागशिरोऽभ्युपैति ह्यकम्पनं त्वेनमवेहि राजन् योऽसौ रतस्थो मृगराजकेतुर्द दुन्वन्धनुः क्षक्रधनुः प्रकाशं करीव भाग्युग्र विवृत्तदंश्रः स इन्द्रजिन्नाम वरप्रधानः। यश्चैष विन्ध्यास्तमतमहेन्द्रकल्पो दन्वीरतस्तोतिरतोतिवीरः। विस्फारयन् चापमतुल्यमानं नाम्नातिकायोतिविष्ट तिविष्टदकाय
वृद्धकाय योऽसौ नवाको नवार्कोदित ताम्र चक्षुरारुह्य घण्टा निनद प्रणादम् गजं खरं गर्जति वै महात्मा महोदरो नाम स एष वीरः योऽसौ हयं काञ्चन चित्रभाण्डम् आरुध्य सन्ध्या ब्रगिरि प्रकाशः प्रासं समुद्यम्य मरीचिनदं पिशाच एषो शनितुल्यवेगः यश्चैष शूलं निशितं प्रगृह्य विद्युत्प्रभं किङ्कर वज्रवेगं वृषेन्द्रमास्ताय शशिप्रकाशम् आयाति योऽसौ त्रिशिरा यशस्वी असौ च जीमूतनिकाशरूपः कुम्भः पृथिव्यूढय सुजातवृक्वक्षाः समाहितः पन्नगराजकेतु विस्फारयन्याति धनुर्विदुन् विदुन्वन् यश्चैव जाम्बूनदवज्रजुष्टं दीप्तं सधूमं परिगं प्रगृह्य आयाति रक्षो बलकेतुभूतो योऽसौ निकुम्भो अद्भुतवीरकर्मा यश्चैष चापासि शरैगजुष्टं पताकिनं पावकदीप्तरूपम् रतं समास्ताय विभात्युदग्रो नरान्तकोऽसौ नगशृङ्गयोधी यश्चैष नानाविधघोररूपैर्व्याघ्रोष्ट्र नागेन्द्रमृगाश्च मृगाश्ववक्त्रैः भूतैर्वृतो भाति विवृत्तनेत्रैः योऽसौ सुराणामपि दर्पहन्ता यत्रैदिन्दुप्रतिमं विभाति छत्रं सितं सूक्ष्मशालकमग्रय अग्रयम् अत्रैव रक्षोऽधिपतिर्महात्मा भूतैर्वृतो रुद्र इवावभाति असौ किरीटी च फलकुण्डलास्यो नगेन्द्रविन्द्योपमभीमकायः महेन्द्रवैवस्वदर्पहन्ता रक्षोऽधिपः सूर्य इवावभाति प्रत्युवाच ततो रामो विभीषणमरिन्दमः अहो दीप्तमा तेजा रावणो राक्षसेश्वरः आदित्य इव दुष्प्रेक्ष्यो रश्मिभिर्भाति रावणः न व्यक्तं लक्षये ह्यस्य रूपं तेजसमावृतम् देवता नवद्वीराणां वपुर्नैवं विदं भवेत् यादृशं राक्षसेन्द्रस्य वपुरे तद्विराजते सर्वे पर्वतसङ्काशा सर्वे पर्वतयोधिनः सर्वे दीप्तायुधधरा योधास्तस्य महात्मनः विभाति रक्षो राजोऽसौ प्रदीप्तैर्भीमदर्शनैः भूतैः परिवृतैस्तीक्ष्णैर्देह देहवद्भिरिवान्तकः दिष्ट्या यमद्य पापात्मा मम दृष्टिपथं गतः अद्य क्रोधं विमोक्ष्यामि सीताहरणसम्भवम् एवमुक्त्वा ततो रामो धनुराधाय वीर्यवान् लक्ष्मणानुचरस्तस्थौ समुद्धृत्य शरोत्तमम् ततः स रक्षोऽधिपतिर्महात्मा रक्षांसि नान्याः महाबलानि द्वारेषु चर्या गृहगोपुरेषु सुनिर्वृतास्तिष्ठत निर्विशङ्काः
इहागतम माम सहितम भवद्भि वनै वनौकस छिद्रमिदं विदित्वा शून्यां पुरीं दुष्प्रसहां प्रपद्य प्रदर्शयेयुः सहसा समेताः विसर्जयित्वा सचिवान् सतस्तान् गतेषु रक्षस्सु यथा नियोगम् व्यधारयद्वानरसागर सागरौघम् महाय जशः पूर्णमिवार्णवौघम् तमापतन्तं सहसा समीक्ष्य दीप्तेषु चापं युधिराक्षसेन्द्रं महत्समुत्पाट्य महीगराग्रं दुद्रावरक्षोऽधिपतिं हरीशः तच्छैलशृङ्गं बहुवृक्षसानुं प्रगृह्य चिक्षेप निशाचराय तमापतन्तं सहसा समीक्ष्य चिच्छेदबाणैस्तपनीय पुङ्कैः तस्मिन् प्रवृद्धो तमसानुवृक्षे शृङ्गेणि विदीर्णे पतिते पृथिव्यां महाहिकल्पं शरमन्तकाभं समाधदे राक्षसलोकनाथः सतं गृहीत्वा निकतुल्यवेगम् सविस्फुलिङ्गज्वलनत्प्रकाशम् बाणं महेन्द्राशनितुल्यवेगं चिक्षेप सुग्रीववधाय रुष्टः ससायको रावण बाहुमुक्तः शक्राशनिस्पर्शवत् वपुः प्रकाशं सुग्रीवमासाद्य बिभेदवेग गहेरिता क्रौञ्च मिवोग्रशक्तिः ससायकातो विपरीतचेता कूजन् पृथिव्यां निपपातवीरः तं वीक्ष्य भूमौ पतितं विसंज्ञं नेदुः प्रहृष्टा युधिचायुधानाः ततो गवाक्षो गवयः सुपेनस्त्वर्थप्रभो ज्योतिमुखो नलश्च शैलं सामुत्पाट्य विवृद्धकायाः प्रदुद्रुवस्तं प्रति राक्षसेन्द्रं तेषां प्रहारं स चकार मेघान् रक्षो दिशो बाणशतैशिताग्रैः तान् वानरेन्द्रानपि वा बाणजालै बिभेद जाम्बूनद चित्रपुङ्गैः ते वानरेन्द्रास्त्रिदशा त्रिदशारिवर्णौर् त्रिदशारिवै श्रीवाणैर्भिन्नानि पुतुर् भुवि भीमकायाः ततस्तु तद्वानरसैन्यमुख्यं सैन्यमुग्रं प्रच्छादयामास स बाणजालैः ते वध्यमाना पतिताश्च वीरा नानद्यमाना भयशल्यविद्धाः शाका मृगा रावण सायकार्ता जग्मुः शरण्यं शरणं स्मर रामं ततो महात्मा स धनुर्धनुष्पान् मान् आदाय रामः सहसा जगाम तं लक्ष्मणः प्राञ्जलिरभ्युपेत्य उवाच रामं परमार्थयुक्तं काममार्य सुपर्याप्तो वधायासि दुरात्मनः विदमिष्याम्यहं चैतम् अनुजानीहि मां विभो तमब्रवीन् महातेज राम सत्यपराक्रमः गच्छ यत्न परश्चापि भव लक्ष्मण संयुगे रावण हि महावीर्यो रणे द्रुपद द्रुतपराक्रमः त्रैलोक्येनापि संक्रुद्धो दुष्प्रसह्यो न संशयः तस्या चित्राणि मार्गस्व स्वच्छित्राणि च लक्षय चक्षुषा धनुषात्मानं गोपायस्व समाहितः राघवस्य वचु श्रुत्वा सम्परिष्वज्य पूज्य च अभिवाद्य च रामाय ययौ सौमित्रि राघवे
सरावनं वारण हस्त बाहुं ददर्श भीमोद्य तदीप्त चापं प्रच्छादयन्तं शरवृष्टि जालैस्तान् वानरान् भिन्न विकीर्ण देहान् तमालोक्य महातेज हनुमान मारुतात्मज निवार्य शरजालानि विदुद्रावस रावणं रथं यतस्य समासाद्य बाहुमुद्यम्य दक्षिणं त्रासयन् रावणं धीमान् हनुमान् वाक्यम् अब्रवीत् देवदानवगन्धैः गन्धर्वैर्यक्षैश्च सह राक्षसैः अवध्यत्वं त्वया प्राप्तं वानरेभ्यस्तु ते भयम् एष मे दक्षिणो बाहुः पञ्चशाख समुद्यतः विधमिष्यति ते देहे भूतात्मानं चिरोषितं श्रुत्वा हनुमतो वाक्यं रावणो भीमविक्रमः संरक्तनयन क्रोधादितं वचनम् अब्रवीत् क्षिप्रं प्रहर निःशङ्कं स्थिरां कीर्तिमवाप्नुहि ततस्त्वां ज्ञात विक्रान्तं नाशयिष्यामि वानर रावणस्य वचः श्रुत्वा वायुसूनुर्वचो ब्रवीत् प्रहतं हि मया पूर्वम् अक्षं तव सुतं स्मर एवमुक्तो महातेज रावणो राक्षसेश्वरः आजगानानि लसुतं नतलेनोरसि वीर्यवान् सतलाभिहतस्तेन चचाल च मुहुर्मुहुः स्थितो मुहूर्तं तेजस्वी स्थैर्यं कृत्वा महामतिः आजगान च संक्रुद्धस्तलेनैवामरिन्दशम् हरिरद्विषम् अमराद्विषं ततस्तेनाभिहतो वानरेण महात्मना दशग्रीव समाधूतो यथा भूमिचले चलः गङ्गामेतं तथा दृष्ट्वा रावणं तलताडितं ऋषयो वानरा सिद्धा नेतुर्देवासुरासुरैः अताश्वस्य महातेज रावणो वाक्यमब्रवीत् साधु वानरवीर्येण श्लाघनीयोऽसि मे रिपुः रावणेनैव मुक्तस्तु मारुतिर्वाक्यमब्रवीत् दिगस्तु मम वीर्यस्य यत्त्वं जीवसि रावण सुकृतु प्रहरेदानीं दुर्बुद्धे किं विकस्थसे ततस्त्वां भामकौ मुष्टिर्निहिष्यत् नयिष्यति यमक्षयं ततो मारुतिवाक्येन कोपस्तस्य प्रज्वले संरक्तनयनो यत्नान् मुष्टिमावृत्य दक्षिणं पातयामास वेगेन वानरोरसि वीर्यवान् हनुमान् वक्षसि व्यूढे सञ्चाल पुनः पुनः विह्वलं तं तदा दृष्ट्वा हनुमन्तं महाबलं रथेनातिरतः शीघ्रं नीलं प्रति समभ्यगात् राक्षसानामधिपति देशग्री दशग्रीव प्रतापवान् पन्नगा प्रतिमैर् भीमैः परमर्माभि भेदनैः दीपयामास नीलं हरिचमूपतिम् समायास्तो नीलो हरिचमूपतिः करेणैकेन शैलाग्रं रक्षोधिपतये सृजत् हनुमानपि तेजस्वी समाश्वस्तो महामनाः विप्रेक्षमानो युद्धेस्तु युद्धेत्सुः सरोपमिदमब्रवीत्
नीलेन सह संयुक्तं रावणं राक्षसेश्वरं अन्येन युध्यमानस्य न युक्तमभिधावनं रावणे रावणोत्तमः तेजस्तं शृङ्गं सप्तभिशरैः आजघान सु आजगानसुतीक्ष्णाग्रैः तद्विशीर्णं पपातः तद्विशीर्णं गिरेशृङ्गं दृष्ट्वा हरिचमूपतिः कालाग्निरिव जज्वालकूपेन वरवीरः सोष्वकर्णद्रुमाञ्छालान् शूतांश्चापि सुपुष्पितान् अन्यांश्च विविधान् वृक्षान् नीलश्चिक्षेपसंयुगे सतान् वृक्षान् समासाद्य प्रतिच्छेद रावणः अभ्यवर्षं च घोरेण शरवर्षेण पावकिम् अभिवृष्टशरौघेण मेघेनैव महाबलः ह्रस्वं कृत्वा ततो रूपं ध्वजाग्रे निपपातः पावकात्मजमालोक्य ध्वजाग्रे समवस्थितं जज्ज्वाल रावण क्रोधात् ततो नीलो ननाद च ध्वजाग्रे धनुपश्चाग्रे किरीटाग्रे च तं हरिं लक्ष्मणोत हनुमांश रामश्चापि सुविस्मिताः गवनोऽपि महातेज कपिलाघव विस्मितः अस्त्रमाहारयामास दीप्तमाग्रे यमद्भुतम् ततस्ते चक्षुषुर्हृष्टा लब्धलक्षाः प्लवङ्गमाः नीललाघवसम्भ्रान्तं दृष्ट्वा रावणमाहवे वानराणां च नादेन समृद्धो रावणस्तदा सम्भ्रामविष्टहृदयो न किञ्चित् प्रत्ययपद्यत शग्नीयेनापि संयुक्तं गृहीत्वा रावणशरं ध्वजशीर्षस्थितं नीलम् उदैक्षत निशाचरः ततो ब्रवीन् महातेज रावणो राक्षसेश्वरः कपो लाघवयुक् युक्तोऽसि मायया परया सह जीवितं ज्वलरक्षस्व यदि शक्तोऽसि वानर तानि तान्यात्मरूपाणि सृजसि त्वमनेकशः तथापि त्वां मया मुक्तः तायकोऽस्रप्रय प्रयोजितः जीवितं परिरक्षन्तं जीवितान् भषयिष्यति एवमुक्त्वा महाबाहु रावणो राक्षसेश्वरः सन्धाय बाणमस्त्रेण चमूपतिम् अताडयत् मोस्त्रमुक्तेन बाणेन नीलो वक्षसि ताडितः निर्दह्यमान सहसा सपपातमहीतले पितृमाहां संयोगात् आत्मनश्चापि तेजसा जानुभ्यामपतद् भूमौ न तु पा प्राणैर्वियुज्यत विसंज्ञं वानरं दृष्ट्वा दशग्रीवोरनोत्सुकः रतेनाम्बुदनादेन सौमित्रिमभिदुध्रुवे आसाद्य रणमध्येतं वारयित्वा स्थितो ज्वलन् धनुर्विस्फारयामास राक्षसेन्द्र प्रतापवान् तमाह सौमित्रिरदीनसत्त्वो विस्फारयन्तं धनुरप्रमेयम् अवेहि मामद्य निशाचरेन्द्र न वानरास्त्वं प्रतियोद्धुमर्हसि सतस्य वाक्यं प्रतिपूर्णघोषं
ज्याशब्दमुग्रं च विना निशम्य राजा आसाद्य सौमित्रिमुपस्थितं तं रोषान्वितं वाचमुवाच रक्षः दृष्ट्यासि मे राघव दृष्टिमार्गं प्राप्तोऽन्तगामी विपरीतबुद्धिः अस्मिन् क्षणे यास्यसि मृत्युलोकं संसाद्यमानो मम बाणजालैः तमाह सौमित्रियविस्मयानो गजेन्द्रं मुद्रुत्त शिताग्रतं श्रं राजन्न गर्जन्ति महाप्रभावा विकस्तसे पापकृतां वरिष्ठ जानामि वीर्यं तव राक्षसेन्द्र बलं प्रतापं च पराक्रमं च अवस्थितोऽहं शरचापपानि आगच्छ किं मोघविकस्तने विकत्तनेन स एव मुक्तः कुपितः ससज्ज रक्षोदिपः सप्तशरान् सुपुङ्क्तान् ताल्लक्ष्मणः काञ्चन चित्रपुङ्कैः चिच्छेदबाणैः निशिताग्रधारैः तान् प्रेक्षमाणः सहसा निकृतान् निकृत्तभोगानिव पन्नगेन्द्रान् लङ्केश्वरक्रोधवशं जगाम ससज्ज चान्यान् निशितान् पृषत्कान् सबानवर्षं तु ववर्ष तीव्रं रामानुजकानुक सम्प्रयुक्तम् क्षुरार्धचन्द्रोत्तमकर्णबल्लैः शरांशचिच्छेदन चुक्षुभे च सबानजालान्यपि तानि मोघानि पश्यन् श्रीदशारिराजः विस्मये लक्ष्मणलाघवेन पुनश्च बाणान् निशितान्मुमोच स लक्ष्मणश्चापि शितान् शताग्रान् महेन्द्रतुल्यो शनिभीमवेगान् सन्धाय चापे ज्वलन प्रकाशान् ससर्ज रक्षोऽधिपतेर्वधाय सतान् प्रचिच्छेद हि राक्षसेन्द्र शितान् शरान् लक्ष्मण माजगान शरेण कालाग्निसमप्रभेण स्वयम्बुदत्तेन ललाटदेशे स लक्ष्मणो रावण सायकार्तश् चचाल चापं शिथिलं प्रगृह्य पुनश्च संज्ञां प्रतिलभ्य कृंशान् चिच्छेद चापं त्रिदशेन्दशग्रो निकृत्त चापं त्रिभिराजगान बाणैस्तथा दाशरथिः शिताग्रैः ससायकार्तो विचचाल राजा कुच्छ्राच्छ संज्ञां पुनरासाद सकृत्तचापशरताडितश्च मेधार्त्र गात्रो रुधिरावसिक्तः जग्राह शक्तिं स्वयमुग्रशक्तिः स्वयम्बुदत्ता युधि देव शत्रुः सतां सधूमानलसन्निकाशम् सन्निकाशां वित्रासनां संयति वानराणां चिक्षेपशक्तिं तरसा ज्वलन्तीं सौमित्रये राक्षसराष्ट्रनाथः तामापतन्तीं भरतानुजोऽस्त्रैः जगानबाणैश्च हुताग्निकल्पैः तथापि सा तस्य विवेशशक्ति भुजान्तरं दाशरथैर्विशालम् सशक्तिमान् शक्ति समाहत सज्ज्वाल भूमौ रुद्रप्रवीरः रघुप्रवीरः तं विह्वलन्तं सहसाभ्युपेत्य जग्राह राजा तरसा भुजाभ्याम् हिमवान् मन्दरे मेरुस्त्रैलोक्यं वासहामरैः शक्यं भुजाभ्यामुद्धर्तुं न शक्यो भरतानुजः
शक्त्या भ्राम्यात्सु सौमित्रिस्ताडितोऽपि स्तनान्तरे विष्णोरमीमांस्य भागं मामन् आमात्यानां प्रत्यनुस्मरत् ततो दानवदर्पघ्नं सौमित्रिं देवकण्टकः तं पीडयित्वा बाहुभ्यां न प्रभुर् लङ्घने लङ्घने भवत् लङ्घने भवत् ततः क्रुद्धो वायुसुतो रावणं समभिद्रवत् आजगानो रसि क्रुद्धो वज्रकल्पेन मुष्टिना तेन मुष्टिप्रहारेण रावणो राक्षसेश्वरः जानुभ्यामगमद् भूमौ चचाल च पपात च आस्यैष नेत्रैः श्रवणैः प्रपात रुधिरं बहु विगूर्णमानो निश्चेष्टो रथोपत्स्त उपाविश विसंज्ञो मूर्छितः चासीन्न न च स्थानं समालभत् विसंज्ञं रावणं दृष्ट्वा समरे भीमविक्रमम् ऋषयो वानरान् शैव नेदुर्देवाश्वसासुराः हनुमानत तेजस्वी लक्ष्मणं रावणार्दितम् आनयत् राघवाभ्याशां बाहुभ्यां परिगृह्यतं वायुसूनो सुहृत्तेन भक्त्या परमया च सह शत्रूणामप्यकम्प्योऽपि लघुत्वमगमत्कपेः तं संहृत्सृज्य सा शक्तिः सौमित्रिं युधि निर्जितम् रावणस्य रथे तस्मिन् स्थानं पुनरुपागमत् रावणोऽपि महातेजः प्राप्य संज्ञां महाहवे आददे निशितान् बाणान् जग्राह च महद्धनुः आश्वस्तस्य विशल्यश्च लक्ष्मणशत्रुसूदनः विष्णो भागममीमांस्यम् आमात् मानं प्रत्यमनुस्मरन् निपातितमहावीरां वानराणां महाचमूं राघवस्तुरणे दृष्ट्वा रावणं समभिद्रवत् अतैनमनुसङ्क्रम्य हनुमान् वाक्यम् अब्रवीत् मम पृष्ठं समारुह्य राक्षसं शास्तुमर्हसि विष्णुर्यथा गरुत्मन्मारुह्यान् मरवैरिणं तच्छ्रुत्वा राघवो वाक्यं वायुपुत्रेण भाषितम् अतारुरोह सहसा हनुमन्तं महाकपिं रतस्थं रावणं सङ्ख्ये ददर्श मनुजाधिपः तमालोक्य महातेज प्रदुद्रावस रावणं वैरोचनमिव क्रुद्धो विष्णुरभ्युद्यतायुधः ध्याशब्दमकरोद्तीव्रं वज्रानिष्पेष निष्ठुरं गिरा गम्भीरया रामो राक्षसेन्द्रमुवाचः तिष्ठ मम त्वं हि कृत्वा विप्रियमीदृशं क्वनु राक्षसशार्दूल गत्वा मोक्षमवाप्स्यसि यदीन्द्र वैव स्वत भास्करात्मा भास्करान् वा स्वयम्भुवैश्चानव्र शङ्करान् वा गमिष्यसि त्वं ददादादिशो वा तथापि मेनाद्य गतो विमोक्ष्यसे यश्चैव शक्त्या निहतस्त्वयाद्या गच्छन् विषादं सहसाभ्युपेत्य स एष रक्षो गणराजमृत्युः सपुत्रपौत्रस्य तवाद्य युद्धे एतेन चात्यद्भुतदर्शनानि शरैजजस्थानकृतालयानि चतुर्दशान्यापत् तव रायुधानि रक्षःसहस्राणि निषूदितानि
राघवस्य वच श्रुत्वा राक्षसेन्द्रो महाबलः वायुपुत्रं महावेगं वहन्तं राघवं रणे रोषेण महताविष्टः पूर्ववैरमनु अनुस्मरन् आजघानशरैर्दीप्तैः कालानलनिशिकोपमैः राक्षसेनाहते तस्य ताडितस्यापि सायकैः स्वभावतेजोयुक्तस्य भूयस्तेजोऽभ्यवर्धत ततो रामो महातेजा रावणेन कृतव्रणम् दृष्ट्वा प्लवगच्छार्दूलं क्रोधस्य वशमेयिवान् तस्याभिसंक्रम्य रथं सचक्रं साश्वद्वच्छद्र महापताकं ससारथिं साशनिकूलखड्गं रामप्रचिच्छेदशितैः शराग्रैः अबेन्द्र शत्रुं तरसा जगान बाणेन वज्राशनिसन्निभेन भुजान्तरे व्यूढ सुजातरूपे वज्रेण मेरुं भगवानिवेन्द्रः या वज्रपातशनिसन्निपातान् न चक्षुभेनापि चचाल राजा स रामबाणाभिहतो वृषार्थ चचाल चापं च मुमोच वीरः तं विह्वलन्तं प्रसमीक्ष्य रामः समाददे दीप्तमदार्थ अदार्थचन्द्रं तेनार्कवर्णं सहसा किरीटं चिच्छेद रक्षोऽधिपतेर्महात्मा तं निर्विशाशी विषसन्निकाशं शान्ताचिषं सूर्यमिवा प्रकाशम् गतश्रियं कृतकिरीटकूटम् उवाच रामो युधि राक्षसेन्द्रं कृतं त्वया कर्म महत्सु भीमं हतप्रवीरस्य त्वताहं तस्मात् परिश्रान्त इति व्यवस्य न त्वां शरैर्मृत्युवशं नयामि प्रयाहि जानामि रणादितस्त्वं प्रवेश्य रात्रिचरराजलङ्काम् आश्वस्य निर्याहि रति सधन्वी तदा बलं प्रेक्ष्यसि मे रथस्थः स एव मुक्तो हत दर्पहर्षो निकृतच्छापः हताश्वसूतः शारादितो भग्न महाकिरीटो विवेश लंकां सहसा स्म राजा तस्मिन् प्रविष्टे रजनीचरेन्द्रे महाबले दानव देव शत्रौ हरिन् विशालया विशाल्यान् सह लक्ष्मणेन चकार रामः परमाहवाग्रे तस्मिन् प्रभग्ने त्रिदशेन्द्रशत्रौ सुरासुरा भूतगणा दिशश्च ससागरा सर्वमहोरगाश्च तथैव भूभ्यम्बुवचरा प्रहृष्टाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकोनषष्टितमः सर्गः।